सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कश्चन आधुनिकः तरुणः रेल्यानम् आरुह्य स्वीये आसने उपविष्टवान्। प्रथमश्रेणीकः प्रकोष्ठकः आसीत् सः। पुरतः कश्चन सहयात्रिकः पुस्तकं पठन् उपविष्टवान् आसीत्। तरुणः तं पृष्टवान्, कुत्र गमनं भवतः? पुस्तकं पार्श्वे संस्थाप्य सः सहयात्रिकः अवदत्, मद्रासं प्रति इति। भवान् पुस्तकप्रियः इव भाति। किं तत् पुस्तकं? तरुणः अपृच्छत्। महाभारतपुस्तकं तत्, सहयात्रिकः अवदत्। एतत् श्रुत्वा सः सहयात्रिकः उपहासपूर्वकं हसन्, किम् एतस्मिन् वैज्ञानिकयुगे अपि एतादृशं पुस्तकं पठ्यते? पुराणकथाः पामरप्रियाः, श्रद्धाजाड्यं भवताम्। मम तु एवं न भाति। महाभारतादिषु प्रतिपादितानि तत्त्वानि अद्यापि सङ्गतानि भवन्ति। अतः परमया एव श्रद्धया एतादृशं साहित्यं पठामि अहम्। एतत् श्रद्धाजाड्यं कथं भवेत्? श्रद्धाजाड्यात् ऋते किम् अन्यतेतत्? वैज्ञानिकं युगमेतत्। यत् प्रयोगेण प्रमाणीकर्तुं शक्येत तदेव अङ्गीकारार्हं भवेत्। एताः पुराणकथाः सर्वथा विश्वासानर्हाः। सहयात्रिकः किमपि अनुक्त्वा तस्य तरुणस्य मुखमेव साश्चर्यम् अपश्यत्। सः तरुणः कथनम् अनुवर्तितवान्। अद्य ये विकासाः जाताः तेषां कारणम् अस्ति विज्ञानम्। विज्ञानकारणतः एव जगति नूतनाः आविष्काराः जायमानाः सन्ति। अतः वैज्ञानिकं साहित्यमेव पठनीयम्, न तु एतादृशम् अवैज्ञानिकं पुराणसाहित्यम्। मद्रास् नगरम् आगतम्। उभौ अपि यानात् अवतीर्णौ। सः प्रयाणिकः तं तरुणम् उद्दिश्य अवदत्, भवता सह प्रयाणम् आनन्ददायकम् आसीत्। बहवः विषयाः ज्ञापिताः भवता इति। सः तरुणः सगर्वं, भवता सह प्रयाणं मम अपि सन्तोषाय अभवत्। एतत् मम सङ्केतपत्रम् इति उक्त्वा स्वसङ्केतपत्रं दत्त्वा, भवतः सङ्केतपत्रं दीयताम्, पुनः कदाचित् मिलाम इति अवदत्। सः सहयात्रिकः स्वकोशात् सङ्केतपत्रं निष्कास्य तस्मै तरुणाय दत्तवान्। तत्र लिखितम् आसीत्, सर् CV रामन्, डैरेक्टर्, इण्डियन् अकाडेमी आफ् सैन्स् इति। तत् पठित्वा सः तरुणः आश्चर्यम् अनुभवन् अपृच्छत्, नोबेल् प्रशस्तिविजेता रामन्वर्यः तत्र भवानेव इति। आम्, अहमेव अस्मि रामन् नाम इति अवदत् सः सहयात्रिकः। सः तरुणः तत्रैव तं साष्टाङ्गं नमस्कृत्य स्वस्य अनुचितव्यवहारार्थं क्षमां याचितवान्।